अथ नादपद्धतिः। श्रुतीनां भूषणानां ते शङ्के रङ्गेन्द्रपादुके मितः सङ्घर्ष सञ्जातं रजः किमपि शिञ्जितम्। श्रुतीनां भूषणानां ते शङ्के रङ्गेन्द्रपादुके मितः सङ्घर्ष सञ्जातं रजः किमपि शिञ्जितम्। मुरभिन्मणिपादुके भवत्याः स्तुतिमाकर्णयतां मया निबद्धाम् अवधीरयसीव मञ्जुनादैः अचमत्कारवचांसि दुर्जनानाम्। विहितेष्वभिवादनेषु वेदैः गमनोदीरितगर्भरत्ननादा मधुरं मधुवैरिपादरक्षे भवती प्रत्यभिवादनं विधत्ते। स्वदते किमिहैव रङ्गनाथो मयि तिष्ठन् यदि वा पदे परस्मिन् इति पृच्छसि देवि नो नमस्मात्। मधुरैस्त्वं मणिपादुके निनादैः अवरोधगतस्य रङ्गभर्तुः गतिषु व्यञ्जितगर्भरत्ननादा प्रतिसल्लपसीव पादुके त्वं कमलानूपुरमञ्जुषिञ्जितानां मुरभिच्चरणारविन्दरूपं महितानन्दमवाप्य पूरुषार्थम् अनघैर्मणिपादुके निनादैः अहमन्नादयितीव गायसि त्वं। मधुवैरिपदाम्बुजं भजन्ति मणिपादावनि मञ्जुषिञ्जितेन पठसीव मुहुः स्वयं प्रजानाम् अपरोपज्ञमरिष्टशान्तिमन्त्रम्। श्रुतिभिः परमं पदं मुरारेः अनिदङ्कारमनेवमित्युपात्तम् इदमित्तमिति ब्रवीषि नूनम् मणिपादावनि मञ्जुभिः प्रनादैः। मुनयः प्रणिधानसन्निरुद्धे हृदि रङ्गेश्वर रत्नपादुके त्वां विनिवेश्य विभावयन्त्यनन्याः प्रणवस्य प्रणिधिं तव प्रणादम्। मधुरं मणिपादुके प्रवृत्ते भवती रङ्गपतेर्विहारकाले अभयातनया समभ्युपेतान् अविसंवादयतीव मञ्जुनादैः। श्रवसोर्मम पारणां दिशन्ति मणिपादावनि मञ्जुलैः प्रनादैः। रमया क्षमया च दत्तहस्तं समये रङ्गधुरीन मानयेताः। अनुयाति नित्यममृतात्मिकां कलां तव रङ्गचन्द्रमणिपादुझङ्कृतम्। श्रवसामुखेन परिभुज्य यत्क्षणात् अजरामरत्वमुपयान्ति साधवः। परुषैरजस्रमसतामनर्थकैः परिवादपैशुनविकथनादिभिः मधुकैटभारि मणिपादुके मम श्रुतिदुष्कृतानि विनिवारयस्वनैः। पादुके परिजनस्य दूरतः सूचयन्ति खलु तावकास्वनाः लीलया भुजगतल्पमुज्जतः श्रीमतस्त्रिचतुरान् पदक्रमान्। देवि दैत्यदमनाय सत्वरं प्रस्थितस्य मणिपादुके प्रभोः विश्वमङ्गलविशेषसूचकं शाकुनं भवति तावकमृतं। दातुमर्हसि तदा मम श्रुतौ देवि रङ्गपतिरत्नपादुके विह्वलस्य भवदीयशिञ्जितं स्वादुकर्णरसनारसायणम्। अहमुपरि समस्तदेवतानाम् उपरि ममैष विभाति वासुदेवः तदिह परतरन्न किञ्चिदस्मात् इति वदसीव पदावणि प्रणादैः। अवनत विबुधेन्द्रमौलिमाला मधुमदशिक्षितमन्थरप्रयाता प्रथयसि परिरब्धशौरिपादा मणिकलहेन वियातजल्पितानि। आस्थानेषु 13 महितान् वर्तयित्वा विहारान् स्थाने स्थाने निजपरिजनं वारयित्वा यथार्हम् वासागारं स्वयमुपसरन् पादुके मञ्जुनादाम् आपर्यङ्कान् न खलु भवतीं रङ्गनाथो जहाति। अन्तर्न्यस्तैर्मणिभिरुदितं पादुके रङ्गबन्धौ मन्दं मन्दं निहितचरणे मञ्जुलं ते निनादम् पश्यन्त्यादिक्रमपरिणतेः प्राक्तनीं तां परायाः
मन्ये मित्रा वरुणविषयादुच्चरन्तीमवस्थाम् प्रख्यातानां परिषदि सतां कारयित्वा प्रतिज्ञाम् प्रायेण त्वां प्रतितविभवां वर्णयन्ती मया त्वम् पादन्यासक्रममनुगुणं प्राप्य रङ्गाधिराजात् पद्यारम्भान् गणयसि परं पादुके स्वैर्निनादैः विष्णोरस्मिन् पदसरसिजे वृत्तिभेदैर्विचित्रैः ऐदम्पर्यं निगमवचसामैककण्ठेन सिद्धम् इत्थं पुंसामणिपुणधियां पादुके त्वं तदेव स्पृष्ट्वा सत्यं वदसि नियतं मञ्जुना शिञ्जितेन आम्नायैस्त्वामणितरपरैः स्तोतुमभ्युद्यतानां मध्ये भक्त्या मधुविजयिनः पादुके मोहभाजाम् शिक्षातत्त्वस्खलितवचसां शिक्षयस्येव पुंसां मात्रादीने स्वयमनुपदं मञ्जुभिः स्वैर्निनादैः लक्ष्मीकान्तं कमपि तरुणं रथ्यया निष्पतन्तं रागाद्रष्टुं त्वरितमनसां राजधानीवधूनां प्रत्यादेशं भजति मधुरैः पादुके शिञ्जितैस्ते चेतोहारी कुसुमधनुष शिञ्जिनी मञ्जुनादः रङ्गाधीशे सह कमलया सादरं यायजूकैः सारं दिव्यं सवहनविशां भोक्तुमाहूयमाने नेदीयोभिर्निगमवचसां नित्यमंहः प्रतीपैः प्रत्यालापं दिशति भवति पादुके शिञ्जितैः स्वैः उपास्य नूनं मणिपादुके त्वां रङ्गेश पादाम्बुजराजहंसीं पत्युः प्रजानामलभन्त पूर्वं मञ्जुस्वनं वाहनराजहंसाः अनादिमाया रजनीवशेन प्रस्वापभाजां प्रतिबोधनार्हां पश्यामि नित्योदितवासरस्य प्रभातनान्दीमिव पादुके त्वां शृणोतु रङ्गाधिपतिः प्रजानाम् आर्तध्वनिं क्वापि समुज्जिहानाम् इतीव मत्वा मणिपादुके त्वं मन्दप्रचारैर्मृदुषिञ्जितासि अन्ते ममार्तिं शमयिष्यतस्ताम् अग्रेसरान्यात्पततो मुरारेः श्रमोपपन्न शृणुयां भवत्याः शीतानि पादावनि शिञ्जितानि स्वादूनि रङ्गेश्वर पादरक्षे श्रोत्रैर्पिबन्तस्तव शिञ्जितानि पचन्त्यविद्योपचितान् शेषान् अन्तर्गतानात्मविदः कषायान् अवैमि रङ्गाधिपते सकाशात् अवेक्षमाणेषु जनेषु रक्षाम् उदारनादां मणिपादुके त्वाम् ओमित्यनुज्ञाक्षरमुद्गिरन्तीम् मधुद्विषस्वैरविहारहेतुः मञ्जुस्वनान् शिक्षयसीव मातः पर्यन्तभाजोर्मणिपादरक्षे पद्माधरण्योर्मणिनूपुराणि प्रास्थानिकेषु समयेषु समागतेषु प्राप्तापदं परिचितं द्विजपुङ्गवेन पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं पुण्याह घोषमिव गर्भमणिप्रणादैः आतध्वनेरुचितमुत्तरमन्तकाले कर्णेषु मञ्जुनिनदेन करिष्यसीति वासं भजन्ति कृतिनो मणिपादरक्षे पुण्येषु देवि पुलिनेषु मरुद्वृधायाः दूत्ये बलेर्विमथने शकटस्य भङ्गे यात्रोत्सवेषु च विभोः प्रतिपन्नसख्या वीरायितानि बिरुदोपहितानि नूनं मञ्जुस्वनैः प्रतयसे मणिपादुके त्वम् स्तोतुं प्रवृत्तमपि मां निगमस्तु तां त्वां व्यासज्यमानकरणं विषयेष्वजस्रम् अन्तर्मणिध्वनिभिरच्युतपादुके त्वं सम्बोधयस्यनुकलं सहजानुकम्पा देवस्य दानवरिपोर्मणिपादरक्षे प्रस्थानमङ्गलविधौ प्रतिपन्ननादां माभैष्टसाधव इति स्वयमालपन्तीं जाने जगत्त्रितयरक्षणदीक्षितां त्वां
स्वच्छन्दविभ्रमगतौ मणिपादुके त्वं पादारविन्दमधिगम्य परस्य पुंसः जातस्वना प्रतिपदं जपसीव सूक्तं विद्रावणं किमपि वैरिवरूथिनीनां रक्षार्थमाश्रितजनस्य समुज्जिहाने रङ्गेश्वरे शरदि शेषभुजङ्गतल्पात् नादास्तव श्रुतिसुखामणिपादरक्षे प्रस्थानशङ्कनिनदात् प्रथमे भवन्ति नित्यं पदाम्बुरुहयोरिह गोपिकां त्वां गोपीजनप्रियतमो मणिपादरक्षे सम्पन्नघोषविभवां गतिभिर्निजाभिः प्रीत्यैव न त्यजति रङ्गसमाश्रितोऽपि प्रायः पदावनि विभोः प्रणतार्तिहन्तुः प्रस्थानमङ्गलविधौ प्रथमोद्यतानि त्वच्चिञ्जितानि सपदि स्वयमारभन्ते कालोचितान् कनककाहलशङ्गनादान् आम्रेडितश्रुतिगणैर्निनदैर्मणीनाम् आम्नाय वेद्यमनुभावमभङ्गुरं ते उद्गास्यतां नियतमिच्छसि सामगानां तान् प्रदानमिव शौरिपदावणित्वं रत्यासुरङ्गनृपतेर्मणिपादरक्षे त्वद्गर्भरत्नजनितो मधुरः प्रणादः सन्दर्शनोत्सुकधियां पुरसुन्दरीणां सम्पद्यते श्रवणमोहनमन्त्रघोषः आकस्मिकेषु समयेष्वपवार्यभृत्यान् अन्तःपुरं विशति रङ्गपतौ सलीलं व्यामोहनेन भवति सुदृशामधीते मञ्जुस्वनेन मदनोपनिषद्रहस्यं यात्राविहारसमयेषु समुत्थितं ते रङ्गाधिपस्य चरणावणिमञ्जुनादं पर्याकुलेन्द्रियमृगग्रहणाय पुंसां सम्मोहनं शबरगीतमिव प्रतीमः प्रायेण सह्यदुहितुर्नदराजकन्या जामातुरागमनसूचनमीहमाना मञ्जुप्रणादसुभगैर्मणिपादुके त्वाम् अन्तर्युतामकृतयौतकरत्नखण्डैः नित्यं विहारसमये निगमानुयातैः विक्षेपताण्डवितगर्भमणिप्रसूतैः नादैः स्वयं नरकमर्दनपादरक्षे नादावसाननिलयं वदसीव नाथं साधारणेषु युवयोर्मणिपादरक्षे देवस्य दानवरिपोस्त्रिषु विक्रमेषु अद्यापि शिञ्जितमिषादनुवर्तमानं न्यूनाधिकत्वविषयं कलहं प्रतीमः प्रायः पदावनि विभोः प्रणयापराधे मानग्रहं शमयितुं महिषी जनानाम् उच्चारयन्ति निनदैस्तव गर्भरत्नानि उद्गातमक्षरमुपाश्रय भारतीनाम् अन्तश्चरेषु पवनेषु जितेष्वभिज्ञाः प्रत्यङ्मुखीं परिणमय्य मनः प्रवृत्तिम् आस्वादयन्ति सरसं मणिपादरक्षे नादावसानसमये भवति निनादम् दाक्षिण्यमत्र नियतं नियता सुधास्मिन् इत्युद्गतो नियतमच्युतपादरक्षे प्रत्येकसंश्रितपदस्तुतये भवत्योः सङ्घर्षवाद इव मध्यमणिप्रणादः सञ्चारकेलिकलहायितगर्भरत्ना सांसिद्धिकं सकलजन्तुषु सार्वभौमं रक्षार्थिनां प्रतयसीव पदावनित्वं रङ्गेश्वरस्य निरवग्रहमानृशंस्यं प्राप्तुं परं पुरिशयं पुरुषं मुनीनाम् अभ्यस्यतामनुदिनं प्रणवं त्रिमात्रं श्रीरङ्गराजचरणावनिषिञ्जितं ते शङ्के समुन्नयन सामविशेषघोषं नित्यं समाहितधियामुपदर्शयन्ति नागेशयं किमपि धाम निजोर्ध्वभागे हृत्कर्णिकामनुगता मणिपादुके त्वं मञ्जुस्वना स्फुरसि वाग्भ्रमरी परेव मानेषु दानवरिपोर्मणिपादरक्षे त्वामाश्रितेषु निगमेष्ववधीरितेषु मञ्जुस्वनैर्वदसि मैवमितीव मातः वेलां लिलङ्घयिषतो मनुजान्निरोद्धुं क्रन्दत्सु कातरतया कर्णव्यपाये
रङ्गोपशल्यचयितेषु जनेष्वलक्ष्यम् आसीदसि त्वरितमस्खलितानुकम्पा मातेव मञ्जुनिनदामणिपादुके त्वम् भास्वत्सुवर्णवपुषां मणिपादरक्षे पद्मासहाय पदपद्मविभूषणानां मञ्जीरशिञ्जितविकल्पितमञ्जुनादा मञ्जूषिकेव भवति निगमान्तवाचाम् रङ्गेशपादकमला त्वदधीनवृत्तेः अन्येषु केषुचिदलक्ष्यमनन्यवेद्यम् आम्नाय गूढमबहिर्मणिभिः क्वणद्भिः नेदीयसां प्रथयसीव निजानुभावम् कालोपपन्नकरणात्यय निर्विचेष्टे जातश्रमे मयि जनार्दनपादरक्षे आश्वासनाय पुरतः प्रसरन्तु मातः वार्ताहरास्तवरवा शमितार्तयो मे संरक्षणाय समये जगतां त्रयाणां यात्रासुरङ्गनृपतेरुपतस्तु शीशु सम्पत्स्यते श्रुतिसुखैर्मणिपादरक्षे मङ्गल्यसूक्तिरणघा तव मञ्जुनादैः गर्भोपलैर्गमनवेगवशाद्विलोलैः वाचालिता मधुबिदो मणिपादुके त्वम् प्रस्तौषि भावितधियां पतिदेवयाने प्रस्थानमङ्गलमृदङ्गविशेषघोषम् पर्यङ्कमाश्रितवतो मणिपादुके त्वम् पादं विहाय परिकल्पितमौनमुद्रा श्रोतुं प्रभोरवसरं दिशसीव मातः नाभीसरोजशयितार्बकसामगीतिम् भोगाय देवि भवती मणिपादरक्षे पद्मासहायमधिरोप्य भुजङ्कतल्पे विश्वस्य गुप्तिमधिकृत्य विहारहीना वाचं यमा किमपि चिन्तयतीव कार्यम् नित्यप्रबोधसुभगे पुरुषे परस्मिन् निद्रामुपेयुषि तदेकविहारशीला मञ्जुस्वनं विजहति मणिपादुके त्वं संवेशमिच्छसि परं चरणान्तिकस्था लास्यं विहाय किमपि स्थितमाश्रयन्ति रङ्गेश्वरेण सहिता मणिमण्डपेषु मञ्जुस्वनेषु विरतेष्वपि विश्वमेतत् मौनेन हन्त भवति मुखरीकरोति विस्मापितेव भवति मणिपादरक्षे वैरोचनेर्वितरणेन तथाविधेन एतावतालमिति देवि गृहीतपादा नाथं त्रिविक्रममवारय देवनादैः सामानि रङ्गनृपते सरसञ्च गीतं लीलागतेषु विनिवारयति स्वतन्त्रः श्रोतुं तव श्रुतिसुखानि विशेषवेदी मञ्जूनि काञ्चन पदावनिषिञ्जितानि तत्तादृशीं प्रथयता रुचिरां स्वरेखां वर्णाधिकेन मधुसूदनपादरक्षे पश्यन्ति चित्तनिकषे विनिवेश्य सन्तो मञ्जुस्वनेन तव नैगमिकं सुवर्णम् मुग्धस्य हन्त भवतीं स्तुवतो ममैतानि आकर्ण्यनो नमयथायत जल्पितानि इत्थं वद त्वमिति शिक्षयितुं प्रणादान् मञ्जूनुदीरयसि माधव पादुके त्वम् आदौ सहस्रमिति यत् सहसा मयोक्तं तुष्टुशता निरवधिं महिमार्णवं ते आम्रेडयस्यथ किमेतदमृष्यमाणा मञ्जुस्वनेन मधुजिन्मणिपादुके त्वम् परिमितपरिबर्हं पादुके सञ्चरिष्णौ त्वयि विनिहितपादे लीलया रङ्गनाथे नियमयति विपञ्चीं नित्यमेकान्तसेवी निशमयितुमुदारान् नारदस्ते निनादान् विहरति विशिखायां रङ्गनाथे सलीलम् गमनवशविलोलैर्गर्भरत्नैक्वणन्त्याः मणिवलयनिनादैर्मञ्जुलैस्ते दिशन्ति प्रतिवचनमुदारं पादुके पौरनार्यः अनुकृतसवनीयस्तोत्रशस्त्रां निनादैः अनुगतनिगमां त्वामास्थितो रङ्गनाथः अनितरविबुधार्हं हव्यमास्वादयिष्यन् विशति चरणरक्षे यज्ञवाटं द्विजानां चरणकमलमेतद्रङ्गनाथस्य नित्यं शरणमिति जनानां दर्शयन्ति यथावत्
प्रतिपदमपि हृद्यं पादुके स्वादुभावात् अनुवदति परं ते नादमाम्नाय पङ्क्तिः रहितभुजगतल्पे त्वत्सनाथे प्रजानां प्रतिभयशमनाय प्रस्थिते रङ्गनाथे प्रथममुदयमानः पादुके तूर्यघोषात् प्रतिफलति निनादः पाञ्चजन्ये त्वदीयः वकुलधरतनुस्त्वं संहितां यामपश्यः श्रुतिपरिषदि तस्या सौरभं योजयन्ति हरिचरणसरोजामोदसम्मोदितायाः प्रतिपदरमणीयाः पादुके ते निनादाः धनुतनयनिहन्तुर्जैत्रयात्रानुकूले शरदुपगमकाले सह्यजामापतन्ति श्रुतिमधुरमुदारं शिक्षितुं ते निनादं परिहृतनिजवासाः पादुके राजहंसाः विहरणसमयेषु प्रत्यहं रङ्गभर्तुः चरणनखमयूकैः सोत्तरीया विशुद्धैः परिणमयसि नादं पादुके गर्भरत्नैः दमयितुमिव शिष्यान् दीर्घिका राजहंसान् परिषदि विरतायां पादुके रङ्गभर्तुः परिजनमपवार्य प्रस्थितस्यावरोधान् मणिनिकरसमुद्यन्मञ्जुनादोपदेशात् अभिलपसि यथार्हं नूनमालोकशब्दम् गुरुजननियतं तद्गोपिकानां सहस्रं दिनकरतनयाया सैकते दिव्यगोपः वशमनयदयत्नाद् वंशनादानुयातैः तव खलु पदरक्षे तादृशैर्मञ्जुनादैः निजपदविनिवेशान् निर्विशेषप्रचारान् परिणमयति भक्तान् रङ्गनाथो यथा माम् इति विहरणकाले मञ्जुषिञ्जा विशेषैः हितमुपदिशसीव प्राणिनां पादुके त्वम् अयमयमिति तैस्तैः कल्पितानध्वभेदान् प्रतिपदमवलोक्य प्राणिनां व्याकुलानां चटुलमणिकलापैः शौरिपादावनि त्वं मुखरयसि विहारैर्मुक्तिघण्टापथाग्र्यम् पदकमलमुदारं दर्शयन्ती मुरारेः कलमधुरनिनादा गर्भरत्नैर्विलोलैः विषमविषयतृष्णा व्याकुलानि प्रजानाम् अभिमुखयसि नूनं पादुके मानसानि मधुरिपुपदरक्षे मन्दबुद्धौ मयि त्वाम् अनवधिमहिमानं त्वत्प्रसादात् स्तुवाणे मणिनिकरसमुत्थैर्मञ्जुनादैः कवीनाम् उपरमयसि तांस्तान् नूनमुत्सेकवादान् शरणमुपगते त्वां शार्गिनः पादरक्षे सकृदिति विधिसिद्धं त्यक्तो कामे विमोहात् प्रचलितमणिजाल व्यञ्जितैः शिञ्जितैः स्वैः अलमलमिति नूनं वारयस्यादरेण विकलकरणवृत्तौ विह्वलाङ्गे विलक्षं विलपति मयि मोहात् बिभ्रति शौरिपादम् परिसरमधिगन्तुं पश्य पादावनि त्वं प्रतिभयमखिलं मे भर्त्सयन्ती निनादैः करणविगमकाले कालहुङ्कारशङ्की धृतपदमुपगच्छन् दत्तहस्तः प्रियाभ्याम् परिणमयतु कर्णे रङ्गनाथ स्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनादम् कमलवनसखीं तां कौमुदीमुद्वहन्तम् सविधमुपनयन्ति तादृशं रङ्गचन्द्रम् प्रलयदिनसमुत्थान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः शिञ्जितैः स्वैः प्रशमयतु भयं नः पश्चिमश्वासकाले रहसि विहरणं ते रङ्गनाथेन सार्धं नियतमनुविधत्ते पादुके यन्निनादः निखिलभुवनरक्षा घोषणा घोषलीलाम् त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तं गतवति हृदि मोहं गच्छता जीवितेन परिकलयतु बोधं पादुके शिञ्जितं ते त्वरयितुमिव सज्जं त्वद्विधेयं मुकुन्दम् उपघ्नं संवित्तेरुपनिषदुबोद्घातवचनं तव श्रावं श्रावं श्रुतिसुभगमन्तर्मणिरवं विजृम्भन्ते नूनं मधुमथनपादावणि मम
द्रवीभूतद्राक्षा मधुरिमधुरीणाः पणितयः विलासै क्रीणन्तो निखिलजनचेतांसि विविधाः विहारास्ते रङ्गक्षितिरमणपादावनिमुहुः विगाहन्तामन्तर्मम विलुठदन्तर्मणिशिला खलात्कारव्याजक्षरदमृतधाराधमनयः श्रुतिश्रेणीस्थेय श्रुतिसुभगशिञ्जामुखरिताम् भजेम त्वां पद्मा रमणचरणत्रायिणि परम् न मुद्रानिद्राण द्रविणकणविश्राणनदशा विशालाहङ्कारम् कमपि घनहुङ्कारपरुषम् तवैतत् श्रीरङ्गक्षितिपतिपदत्रायिणि नृणाम् भवत्यागश्चिन्तारणरणकभङ्गाय रಣಿतम् शरीरे स्वं भावं प्रथयति यदा कर्णनवशात् ननः कर्णे भावी यममहिषघण्टा घनगणः परित्रस्ताः पुण्यद्रवपतनवेगात् प्रथमतः क्षरद्भिः श्रीरङ्गक्षितिरमणपादावनितदा विदामासुर्देवा बलिमथनसंरम्भमणगैः प्रणादैस्ते सद्य पदकमलविक्रान्तिपिशुनैः स्वेषु स्वेषु पदेषु किं नियमयस्यष्टौ दिशामीश्वरान् स्वैरालापकथा प्रवर्तयसि किं त्रय्या सहासीनया रङ्गेशस्य समस्तलोकमहितं प्राप्तापदाम्भोरुहम् मा भैषीरिति मामुदीरयसि वा मञ्जुस्वनैः पादुके रङ्गे देवि रथाङ्गपाणिचरणस्वच्छन्दलीला सखी स्तोकस्पन्दितरम्यविभ्रमगते प्रस्तावकं तावकम् कालोपागतकालकिङ्करचमोहुङ्कारपारम्परी दुर्वारप्रतिवावदूकमनघं श्रोष्यामि शिञ्जारवम् त्वच्चिञ्जारव शर्करारस सदा स्वादात् सतामुन्मदा मातर्माधव पादुके बहुविधां प्रायश्रुतिर्मुह्यति सारासारसकृद्विमर्शनपरिम्लानाक्षरग्रन्थिभिः ग्रन्थैस्त्वामिह वर्णयां यहमतस्त्रासत्रपावर्जितः तवाम्ब किल खेलत्कां गतिवशेन गर्भाश्मनां रमारमणपादुके किमपि मञ्जुभिः शिञ्चितैः पदस्तुतिविधायिभिस्त्वदनुभावसिद्धान्तिभिः सयूत्यकलहायितं श्रुतिशतं समापद्यते क्षिपतिमणिपादरक्षे नादैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षोपेक्षा प्रतीक्षणविलम्बम् क्षिपतिमणिपादरक्षे नादैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रतीक्षणविलम्बम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे नादपद्धतिश्चतुर्दशी।